सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कः उपायः श्रेष्ठः? एकस्मिन् दिने अरण्यमार्गे शृगालः मार्जालः च मिलितवन्तौ। तौ तु सुहृदौ, अतः तौ कुशलसम्भाषणे मग्नौ जातौ। तदवसरे शृगालः अवदत्, एतस्मिन् प्रपञ्चे अहं यावतः उपायान् जानामि तावत्तु कोऽपि न जानाति। तच्छ्रुत्वा मार्जालः उक्तवान्, एवम्, अहं तु एकमेव उपायं जानामि, कृपया मामपि तान् उपायान् पाठयतु इति। तदा शृगालः अवदत्, अवश्यम्, अत्र किं कष्टं? तावता एव अनतिदूरात् शुनकानां भषणं श्रुतम्। इदानीं किं करणीयं? शृगालः अपृच्छत्। तदा मार्जालः, अहं तु वृक्षारोहणरूपम् एकम् एव उपायं जानामि। अतः अहं वृक्षम् आरुह्य उपविशामि। परं तव किमपि कष्टं न स्यात्। त्वं तु बहून् उपायान् जानासि एव, तेषु कमपि उपायान् आश्रय इति उक्त्वा झटिति वृक्षम् आरुह्य पर्णानां मध्ये आत्मानं गोपितवान्। मार्जालस्य पुरतः अपमाननं न भवेत् मम इति चिन्तयन् शृगालः चिन्तामग्नः अभवत्। तस्मिन् समये एव शुनकाः शृगालस्य समीपम् आगतवन्तः। तदा शृगालः, अधुना एकः एव उपायः अवशिष्टः अस्ति, स तु पलायनं नाम इति विचिन्त्य ततः धावनम् आरब्धवान्। पतन् स्खलन् च सः महता कष्टेन धावितवान्। एतेन शृगालस्य शरीरे क्षताः अभवन्। तेन रक्तस्रावः अपि जातः। तद्दिने शृगालेन अवगतम्, अर्थहीनेभ्यः शतात् उपायेभ्यः अपि प्राणरक्षणोपकारकः एकः एव उपायः वरम् इति।